श्री स्वामी समर्थ. जय जय स्वामी समर्थ. दत्तकृपा प्राप्त करण्यासाठी आणि आपल्या जीवनातील सर्व संकटांचा समूळ नाश करण्याकरता दत्तमाला मंत्राचं पठन श्रवण अवश्य. ओम नमो भगवते दत्तात्रेयाय स्मरणमात्र संतुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानंदात्मने बालोन्मत्पिशाचवेशाय महायोगिने अवधूताय अनुसयानन्दवर्धनाय अत्रिपुत्राय ॐ भवबन्धविमोचनाय आं असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रौं असाध्यकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्त्रयवशीकरणाय सोऽहं सर्वमनक्षोभणाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वषट वशीकुरु वशीकुरु वौषट आकर्षय आकर्षय हुं विद्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठ ठ स्तंभय स्तंभय खें खें मारय मारय नमः संपन्न संपन्नय स्वाहा पोषय पोषय परमंत्र परयंत्र परतंत्राणि छिन्दी छिन्दी ग्रहां निवारय निवारय व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं विद्रावय विद्रावय देहं पोषय पोषय चित्तं तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा।